शुद्ध्यावर्तनमरकमोहारकपाञ्चजन्य सिंहालङ्केतनवखण्डमण्डिते सौम्यवती पुण्यक्षेत्रे सत्यव्रतेदुगिरि पाण्डुरङ्गुहो बिलप्रपति भगवद्दिव्यदेशाना ताम्रपर्णी कावेरी पयस्विनी कृतमाला बाहुधा सुवर्णमुखी पिनाकिनी कृष्णानदीनाञ्चोत्तरदेशे गोदावर्याः उत्तरदते काश्यादि निखिलपुण्यक्षेत्रादि हिमवन्मेरोर्दक्षिणदिग्भागे परसंख्याता संख्याता वर्षचतदीविनः ब्रह्मणः प्रथम परार्थानन्तरं भूमण्डलस्योपरि स्थितभुवस्य वर्महर्जनस्तपस्तत्यबलालोकानामुपरि ब्रह्माण्ड कटाहस्योपरि भागे अनेककोटिमन्यर्केन्दु दिव्यविमाने दिव्यरत्नमयानन्दमण्डपे धर्माद्यष्टमूर्तिधारितोपरि सहस्रदलपरिणितमहापद्मस्य पूर्वादीशानान्तदलेषु विमलाद्यष्टभिः परिवृतः तदुपरि अग्निमण्डलादिमण्डलत्रये अनेककोटिसूर्यप्रकाश दिव्यसिंहासनस्योपरि प्रतिष्ठितस्य अखिल जगन्मातृश्रीभूनीलाभिः परिसेव्यमानस्य प्राच्यादेशानपर्यन्तं वासुदेवादिमूर्तिभिस्तेषां शक्तिभिः परिसेव्यमानस्य तद्बहिः आदिवराजाद्यष्टविद्येश्वरैः परिसेव्यमानस्य सुदर्शनादि दिव्यायुधधारिभिः परिसेव्यमानस्य तद्बहिः अनन्तगरुड विश्वक्सेनादि नित्यैः परिसेव्यमानस्य द्वाराध्यक्षैः चण्डादिद्वारपालैः परिसेव्यमानस्य तद्बहिः इन्द्राद्यष्टलोकपालैः परिसेव्यमानस्य कुमुदाद्यष्टपार्षदेश्वरैः परिसेव्यमानस्य तद्बहिः परितः पञ्चकालपरायणैः भगवच्छेषकर्मनिष्ठैः सालोक्यादिपदस्थितैः नित्यतृप्तैः परिसेव्यमानस्य अखिल जगत्सृष्टिस्थितिसंहारकारणकर्तृभूतस्य वासुदेवस्य शङ्खचक्रगदाशार्ङ्गकृपाण पञ्चायुधधरस्य दिव्यरत्नखचितकेयूरहारनूपुरकौस्तुभमणिकुण्डलमण्डित श्रीदेवदेवस्य श्रीमन्नारायणदयावतीर्णकासारभूतमहदाक्वज भक्तिसार षडगोपकुलशेखर विष्णुचित्तभक्ताङ्घ्रिरेणु परकालादिदिव्यसूरिभिः आचार्य पङ्कजाक्षराममिश्रयामन गोष्ठे पूर्णवररङ्गकाञ्चे पूर्णादि ज्ञानसूरिभिः रामानुजादिस्वाचार्यवर्यैः भृगपुलस्य पुलः क्रतुमरेचि दक्षाङ्गेरस अत्रिसंज्ञकैर्महर्षिभिः नवब्रह्मादिभिस्तूयमानस्य सनन्दन सनत्कुमार सनत्सुजात पराशर पुण्डरेक व्यासाम्बरेश बलिरुक्माङ्गदार्जुन विभीषण हनुमद्गरुड शेष वाल्मीक्यादि परम भागवते संस्तूयमानस्य कटाक्षमात्र सञ्जनित सहस्राक्षादि विजय विभव विलासायाः लोकजनन्याः कमलालयायाः कमल सलील संवाहित मृदुचरण कमलस्य श्रीमन्नारायणस्य अव्याहत दिव्याज्ञया प्रवर्तमानस्य विष्णु दिव्य नाभे कमल संभूतस्य सकल जगत्सृष्टुः परार्धद्वय जीविनः चतुर्मुख ब्रह्मणः प्रथम परार्धानन्तरे परार्धे पंचाशताधिवर्षे प्रथम मासे प्रथम पक्षे प्रथमे घने द्वितीय यामे तृतीय मुहूर्ते त्रयोदश घटिकायां प्रथम प्राणायाम काले नामधेयेन्द्र समये पार्थिवानंत कूर्म श्वेत वराह सावित्री मनु ब्रह्म प्रलयाख्य सप्तकल्पानां मध्ये वराह कल्पे स्वायंभव स्वारोजुष उत्तमताम सरीवत चाक्षुष वैवस्वत सूर्याग्नि धर्म ब्रह्म रुद्रकाच्य भौच्य चतुर्दश मन्वन्तराणामन्तरे अतीतेषु सप्तमे वैवस्वतमन्वन्तरे तत्रैक सप्तति महायुगानां सप्तविंशति गते विंशतितम महायुगे कृतत्रेतद्वापर युगेषु गतेषु द्वात्रिंशत् सहस्रान्वित चतुर्लक्ष संख्याब्दे वर्तमाने कलियुगे युधिष्ठिर विक्रमार्क शालिवाहन विजयाभिनन्दन नृपनागार्जुन शकानां मध्ये शालिवाहन शके अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवादे षष्टि संवत्सराणां मध्ये पराभव नाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे श्रीरामनवम्यां शुभतिथौ भृगुवासरे पुनर्वसु नक्षत्रे शुभकर्ण एवं गुण विशेषण विशिष्टायाम् एवं विशिष्टे शुभे अभ्युदय मुहूर्ते अंता కూడా ఒక్కసారి మమ అని స్మరించండి మమ యజమానస్య
జన్మ ప్రభృతి బాల్య కౌమార యవ్వన వార్ధకేషు జ్ఞానాజ్ఞానతో మనోవాక్కాయ కర్మకృత వృత్తావృత్త ప్రకీర్ణకాక్రాంత సమస్త దురితక్షయ ద్వారా వాలుకాభిः సప్తఋషి మండల పర్యంతం కృతరాశేర్వసహస్రావసానే ఏకైక వాలుకాపకర్ష క్రమేణ సర్వరాశ్యపకర్షణ సంమిత కాలే తిలై సూర్యమండల పర్యంతం కృతరాశేర్వర్షసహస్రావసానే ఏకైక తిలాపకర్ష క్రమేణ సర్వరాశ్యపకర్షణ సంమిత కాలే యవైశ్చంద్రమండల పర్యంతం కృతరాశేర్వర్షసహస్రావసానే ఏకైక యవాపకర్ష క్రమేణ సర్వరాశ్యపకర్షణ సంమిత కాలే శతకవ్యూతి సంమిత గోలోమభిర్ధ్రువ మండల పర్యంతం కృతరాశేర్వర్షసహస్రావసానే ఏకైక గోలోమాపకర్ష క్రమేణ సర్వరాశ్యపకర్షణ సంమిత కాలే త్రిగుణితాగ్నిష్టోమాతిరాత్ర వాజపేయ పౌండరీకాది శతకృత పుణ్యఫలావాప్త్యర్థం శ్రీ విష్ణులోకే అంతా ఒక్క మారు చెప్పండి. మయా సహా దశ పూర్వేశ దశాపరేశ మద్వంశ్యానా సర్వేషా పితॄణా